स्कन्दवेदपादस्तवः यो देवानां पुरो दित्सुरर्तेभ्यो वरमीचितम् अग्रे स्थितः स विघ्नेशो ममान्तर्हृदये स्थितः महपुरा वै बुधसैन्धवश्री शराटवीमध्य गतं ह्यदन्तः श्रीकण्ठफालेक्षणजातमीडे तत्पुष्करस्या यतनाब्धिजातं महो गुहाख्यं निगमान्तपङ्क्तिं मृग्याग्रिपङ्केर्वयुग्ममीडे साम्बो वृषस्तः सुतदर्शनोत्को यत्पर्यपश्यत् शरीरस्य मध्ये त्वामेव देवं शिवफालनेत्र महो विवर्तं परमात्मरूपं तिष्ठन् व्रजन् जाग्रदहं शयानः प्राणेन वाचा मनसा बिभर्मि नमो भवानी तनुजायतेस्तु विज्ञाततत्त्वा मुनयः पुराणाः यमेव शम्भुं हरिमब्जयोनिं यमीन्द्रामाहुर्वरुणं यमाहुः कोटिरकोटिस्तमहार्धकोटिमणिप्रभाजालवृतं गृहं त्वाम् अनन्यचेता प्रणवाब्जहंसं वेदाहमेतं पुरुषं महान्तं स नोवतु स्वालिकपङ्किजीव ग्रहं गृहीतायत चन्द्रकण्डः गृहादसीयन्तमिदं स्वरूपं परात्परं यन्महतो महान्तं स्वर्गापगामद्युग पुण्डरीकदलप्रभो जैत्रविलोचनस्य अक्ष्णां सहस्रेण विलोक्यमानं न सन्दृशो तिष्ठति रूपमस्य हेमद्विषत्कुण्डलमण्डलाढ्य गण्डस्थलीमण्डिततुण्डशोभः ब्रह्मत्वमेति गुहो मुनीन्द्रैः ह्यदा मनीषा मनसा विक्लप्तः सुपक्वबिम्बाधरकान्तिरक्त सन्ध्यामृगाङ्कायिदन्तपक्तिः गुहस्य नः पातु विलोलदृष्टिः येनावृतं कंचदिवं महीं च करीन्द्रशुण्डायितदोप्रकाण्ड द्विष्टक्केयुरविराजमानां गृहं रूढानि भवमप्रमेयं न चक्षुषा पश्यति कश्चनैनं स्वकीयदोर्दण्डगृहीतचण्ड कोदण्डनिर्मुक्तपृषत्कषण्डैः त्रिविष्टाभान्धरणैरशून्यान् यः सप्तलोकान् नृकानुदिशश्च सौवर्णहारादिव भूषणोज्ज्वल मणिप्रभालीडविशालवक्षाः स्कन्दः स मां पातु जिताब्जयोनिः अजायमानो बहुधा विजायते देवः सः वैहारिकवेषधारी लीलाकृताशेषजगद्विमर्दः शिखिध्वजः पातु भयङ्करेभ्यो यः सप्तसिन्धूनदापृति त्वां षडाननो द्वादश बाहुदण्डः श्रुत्यन्तगामी द्विषडीक्षनाड्यः भीताय मह्यं गिरिजातनूजो हिरण्यवर्ण्यस्त्वभयं कृणोतु यो दानवीने वानीकभयङ्कराटवी समूलकोत्पाटन चण्डवातः शान्मातुरः संहत सर्वशत्रुः अतैकराजो ह्यभवञ्चनानाम् अतीव बालः प्रवया कुमारो वर्णीयुवा षण्मुख एकवक्त्रः इत्थं महस्रद्वदुदा विरासी द्वदेकमव्यक्तमनन्तरूपं यदीयमायावरणाख्यशक्ति तिरोहिता तान्तः करुणा हि मूढाः न जानते त्वां गृहं तं प्रपद्ये परेण नाकं निहितं गुहायं गुरुपदेशादिगतेन योग मार्गेण सम्प्राप्य च योगिनस्त्वां गुहं परं ब्रह्म हृदम्बुजस्त्वं विभ्राजते तद्यतयो विशन्ति यो देवसेनापतिरादराद्वै ब्रह्मादिभिर्देवगणैरभिष्टुतः तं देवसेनान्यमहं प्रपद्ये विश्वं पुराणं तमसः परस्तात् यदम्बुजान्तर्दहराग्रवर्ती वृषानुमध्यस्थपरात्मरूपात् गुहत्सु सूक्ष्मान्मय प्रतीयो रतः परं नान्यद नीयसं हि तव प्रसन्नेश बहुप्रदत्त वरप्रमत्तासुरभीतिभाजां सुपर्वणां स्कन्दभवान् शरण्यः इन्द्रस्य विष्णोर्वरुणस्य राज्ञः स एव देवो गिरिजाकुमारो राजा समित्रं स हि नो वरेण्यः भ्राता स बन्धुः स गुरुः स्वसा च स एव पुत्रः स पिता च माता स्वराज्यदात्रे स्वसुतां वितीर्य
तां देवसेनां सुकुमारगात्रम् आराधयत्यन्वहमाम्बिकेयम् इन्द्रो हविष्मान् सगनो मरुद्भिः देवेन येनालदुविक्रमेण हतेषु सर्वेष्वपि दानवेषु पुरेव देवाः स्वपदेदि चक्रुः इन्द्रश्च सम्राङ्गृणश्च राजा षण्मातुरोऽसौ जगतां शरण्य स्तेजोर्नपामः पवनश्च भूत्वा संरक्षणायेव जगत्सु देवो विवेशभूतानि चराचराणि करौ युवामञ्जलिमेव नित्यम् उमाङ्गजाताय विदत्तमस्मै एष प्रसन्नः सुकुमारमूर्ति रश्मासु देवो द्रविणं ददातु निधिः कलानां दधिर्यनान् पतिर्जनानां सुररिर्मुनीनां कदा प्रसीदेन्मयि पार्वतेयः पिता विराजां वृषभो रयीणां सौन्दर्यवल्ली तनुसौकुमार्य सरोजपुष्पन्दय मानसो यः चचार कान्तारपतेषु देवः स नो ददातु द्रविणं सुवीर्याम् इतोऽपि सौन्दर्यवदस्तु देह मितीव हुत्वा शिवफालनेत्रे जातस्थः किं स कुमार एव कामस्तदग्रे समवर्ततादि मुमुक्षुलोकाः शृणुत प्रियम्बो भजध्वमेनं गिरिजाकुमारम् अस्यैव देवस्य परात्मतेति यदि प्रतीक्षा कवयो मनीषा धेनुर्वह्निः कामदोग्ध्रीः सुवत्साः कुण्डोद्रिग्रा देहि नस्त्वं सहस्रं भक्तादिग्नं देवदेवं शलास्यं विद्माहि त्वां गोपतिं शूरगोणां वन्दामहे बर्हिणवाहनस्थिं वनीपकाशेषमनीषतप्रदं तोष्टूयमानं बहुधा पदेते सङ्गादनेन निमिषेण जिष्णा दिग्भ्यो दशभ्यः परितः पुनः पुनः परशतायात शिशे विशावताम् अनुग्रहायैव षडाननो हसौ प्रत्यङ्गतिष्ठति विश्वतो मुखः कूर्मः फणीन्द्रश्च तथा फणावृतो दिग्दन्तिनश्चैव कुलाचला अपि भूत्वाम्बिकेयः प्रतितः प्रतापवान् ब्रह्म्यात तिष्ठद्भुवनानि धारयन् यो वै स्कन्दः पृष्ठः शम्भोः सत्यं ज्ञानं ब्रह्माद्वैतम् ओङ्कारार्थं प्राह रमेत्तं सुब्रह्मण्यों सुब्रह्मण्यों यो जाह्नवी शररण्यहृदाम्बोजे बभौ पुरा तस्मै नमः षण्मुखाय महासेनाय धीमहि यद्दक्षिणकराब्जोजमिष्टदं स्वानुजीविनां तेभ्य इन्द्रादिसेनानां सेनानिभ्यश्च वो नमः देवतानां ऋषीणां च भक्तानामपि योगिनां भूतानामपि वीराणां पतीनां पतये नमः नमस्तेस्तु महेशानभीतेभ्यः शूरपद्मनः सुनासीरमुखेभ्यस्त्वं स्वस्तिदा भयङ्करः कटाक्षवीक्षणापास्त निखिलाव्याधितबन्धन देवसेनापते स्वामिन् अभित्वां शूरनूनुमः अन्तश्चरसि भूतेषु त्वमेकः सूक्ष्मरूपतः त्वमेव निगमान्तेषु परमात्मा व्यवसिस्ततः महीदौरन्तरिक्षं च वायुरोपानलोम्बरं सुब्रह्मण्यजगन्नाथ त्वयि सर्वं प्रतिष्ठितं शैशवे त्वं महासेन बन्दीकृत्य प्रजापतिम् अस्राक्षीस्तान्यता पूर्वं मनुष्या पशवश्च ये वेदान्तकन्दरीवत्ति गुहाषडानने त्रिलोकीयं त्वयि विभो नावेवान्तः समाहितः कलामुहूर्ताः काष्ठाश्च मासा वर्षायुगानि च त्वयि वल्लीश निहिता निमेषासृटुभिः सह रोगकान्तारदावग्रे मृत्युकच्च हुताशन शूरग्न त्वत्प्रतापेन रेजति रोदसी उभे परं ब्रह्म विचित्वन्तो हृदयाम्बोजमध्यगं योगिनो नारदाद्यास्त्वां सदा पश्यन्ति सूरयः हतशूरमुखाशेषदैतेयं त्वां गृहास्तुवन् अग्राविष्णुचेन्द्रवायु सोमो दाता बृहस्पतिः वाचालयस्य वाचं त्वं सचक्षुः कुरुषे दृशम् आश्रितेभ्यो जगन्नाथ शिवो नः सुमना भव स एव जगतः कर्ता भर्ता हर्ता जगद्गुरुः कुमारः सच्चिदानन्दः सोच्चरः परमं स्वराट् असुरान् शूरपद्मादीन् हत्वा शरवणोद्भवः देवान् स्वस्वपदे कृत्वा सम्राडेको विराजसि तव दृष्ट्वा विश्वरूपं सहर्षभयवेपतु त्वमास्तु वन्नातिथेयाः बृहस्पतिपुरोहिताः किन्नरा गरुडा नागा यक्षा सान्ध्या मरुद्गणाः ऐन्द्रीशं त्वामहरः विश्वे देता उपासते
विश्वासान् मनुष्यीणां च प्रजानां पशुपक्षिणां चराचराणां जगतां ध्रुवो राजा विशामयम् अम्बोजसंवर्तिकासु राजहंसा इव प्रभो मही मदीयह्यहृदयाम्बोजे ध्रुवतिष्ठा विचाचलिः लीलामात्रकृता शेषभुवनाद्विगिरिजासुतात् अथर्वचातरुक्साम यजुस्तस्यामदाजयत तिले तैलमिव प्रोतं द्रद्याजामिव षण्मुखे मनोसूत्रमिव स्यूतं ब्रह्मविश्वमिदं जगत् यस्तप्राप्तदीनदृशीन् शापादुद्धारहरात्मजः मातुः स्तनसुधापूरे पुत्रः प्रमुदितोदयन् इज्यया पूजया स्तुत्या भक्त्या च परिचर्यया ध्यानेन तपसा च त्वं देवं मनसि ईडते श्रुतिस्मृत्यागमाद्युक्तकर्मणं फलदायिने स्कन्दाय तुभ्यं मखिभिः श्रद्धया क्रियते हविः मूर्धादौरम्भं नाभिरुरुबूरतलं पदे षण्मुखस्येत्येवमाहुः अन्तर्विश्वमिदं जगत् भक्तशान्तापशमन प्रावृषेण्यघनागणात् स्कन्दादन्यं मनोमागाः सदृष्टो मृडयातिनः जिह्ने त्वमुच्चैर्निस्तन्द्रा रात्रिदिन्मम विष्टुः देवसेनं महासेनम् अदुग्धा इव धेनवः अकलङ्काशरश्चन्द्र विलसत्वन्मुखश्रुताः मन्दस्मितसुधाधारास्ता मे कृण्वन्तु भेषजं देवानि जिमहे पूर्वं तपश्चक्रुमहे पुरा यद्गुहो देवतास्माकं कविगृहपतिर्युवा मदीयह्यदाम्बोज निर्यूहमणिमच्चके षडाननत्वत्पादः स्यादियान् प्रादेशसंमितः चिरन्तनवचः स्तुत्यः प्रणवाम्बुज षट्पदः करोतु देवसेनेशः शिवानः प्रदिशो दिशः दैतेयवधन सन्नदो भवान् पवनसारथिः द्विलक्षमर्वत्वतो हैमे रथे युक्ता त्वितिष्ठति गगनोच्चितकोदण्डकिरीटं शूरमाहवे विभेदितं त्वं नारचैः सहस्रेण शतेन च ऐशाल्लाटनयनात् जातं बर्हिर्यतारणेः मूर्च्छवो गृहं ब्रह्म विचिन्वन्तु मनीषया हिरण्यज्योतिषं स्कन्दं याचद्वम्बो वनीपकाः ऐशोत्तिनः पूरयति प्रजया च धनेन च सन्निधास्यति किं स्वामी भवनाम्बुरुहेक्षणः तावकं मञ्जुलं रूपं स्मर्यते न च दृश्यते यतस्त्वं जगतामेशम् आशिषेशिखिवाहन ततो देहि बहून् व्रीहान् न कृष्टा ये च कुष्ठजाः धनधान्यगृहान् पुत्रान् देहि देवदयानिधे त्वामाश्रिते त्वामाश्रितेष्टदीति कर्णाभ्यां भूरि विश्रुतं भक्तेभ्यो मुचुकान्दक्य प्रमुखेभ्यो यथा गृह प्रादस्तथा देहि मह्यमच्युतां बहुलां श्रियं भक्तान् तत्पुत्रसुह्यदः तन्मातृपितृसोदरान् पाहि स्कन्दपुनश्चाश्च द्विपदो ये चतुष्पदः चोरव्याद्रिपिशाचा पिशाचाकु सर्पकीटादि बाधकात् भक्तान् निशासु संरक्षन् त्रिषु लोकेषु जागृहि दानवेष्वपि दैत्येषु राक्षसेष्वप्यरातिषु पिशाचेष्वपि गाङ्गेय विक्रमस्व महानसि आदिभिर्व्याधिभिश्चैव पीडितानामहर्निशं दूतानां वपुषि स्वामिन् नासुवोर्जमिषं च नः अतितीव्रेण तपसा तप्यमाना अहर्निशम् उपासतं त्वां तप्त्याद्याः अत हैनं पुनर्षयः ध्यानावाहनपूजेभ्यः परिचर्यास्तुतिष्वहम् अज्ञो मे सफलां पूजां कृणुहि ब्रह्मणास्पते असुरान् राक्षसान् क्रूरान् देवयज्ञविघातकान् जहि देवेश यस्मात् त्वं रक्षोहामीव चातनः दुर्वृत्तेभ्यो धनं दत्से नीचेयोऽपि धनं बहु न ददासि कुतो मह्यम् एतत् पृच्छामि सम्प्रति मुखैरेतान् महारौद्रान् दूरीकुरु जगत्पते मम स्वामिभ्यः काक्षन्ते येस्तेना ये च तस्कराः गृहत्वत्पादभक्तानां गेहे जाग्रत्वहर्दिवं वीरबाहुमुखा वीर ते नित्यानुचरास्तव त्रिशङ्क्विलोचनेष्वेक
तत्कटाक्षेण लक्षयन् आडयं करोतु मां स्कन्दः पर्जन्यो वृष्टिमानिव भयानकासुरानीक कान्दीशिकाः पुरा खलु गृहं त्वां शरणं प्रापुः इन्द्रेण सह देवताः त्वमेव कीर्तयन् देवध्यायन् शृण्वन् प्रपूजयन् गृहत्वत्पादभक्तोऽहं जीवानि शरदः शतं कृपादुग्धाम्बिकल्लोल लायामानापाङ्गवीक्षणा देहि मे गृहं ब्रह्मयुधिर्दायुस्त्वमिहेशिषे पुरारातीक्षणपयः परावारा सुधाकर षट्वक्त्रदेहि कृपया मयि मेधां मयि प्रजां भक्ता च तक वृन्देष्टवर्षिधाराधर प्रभो अस्मान् साञ्जीवय स्वामिन् अस्मिन् लोके शतं समाः भीता वयं महासेन पतितुर्गे वनेयतः चोरव्याघ्रिपिशाचेभ्यः ततो नो अभयं हृदि व्याधयः शूलकृष्टार्षः प्रमेहाद्या यतः सदा पीडयन्ति पिशाचाद्या ततो नो देहि भेषजम् त्वदीयपादकमलद्वानवर्मिता विग्रहान् कुहकां मोहकाः क्षुद्राः मास्मान् प्रापन्न रातयः धनदानपशुक्षेत्रबलेश्वर स्म दपेक्षया देवसेनापते स्माकम् अदरे सन्तु शत्रवः अरातिकुलनिर्मूला नालाङ्क्रिमीनविक्रम अकारणेन बहुधा यो नो द्वेष्टि स ऋष्यतु मन्त्रैर्यन्त्रैस्तथा तन्त्रैरौषधैरायुधैरपि जिगांसति च योगस्मा स्वदिशन्मे बहुर्शोचतु अखण्डलारीणसुरान् त्वं तु स्पर्धावतो यथा जहि गाङ्गेयतौ मर्त्यो चाहं द्वेष्टि यश्च मां त्वन्नाम कीर्तनपरक्षेमङ्कर कराम्बुज तमिमं संहर स्वामिन् यच्छ नो द्वेषते जनः दूरेऽन्तिके वा यः शत्रुः अस्माननपराधिनः शपत्येनं जहि स्कन्द यश्च नः शपथः शपात् चक्षुषा मनसा वाचा मन्त्रेण हवनेन च तत्कृत्यां नाशय स्वामिन् भ्रातृव्यस्याभिदासतः मच्छिद्रान्वेषणः शत्रोधनमायुः प्रजाः पशून् सर्वान् नाशय शूरघ्न मा तस्योच्चेषि किञ्चन अविद्वांसश्च विद्वांसः स्वप्ने जाग्रति वागृह तेभ्यो मोचय मां यद्यदेनांसि चक्रुमा वयमूचिम यद्येव जिह्नया देवहेलनम् ऐनसो मोचयाग्रेय त्वं हि वेत्त यथा ततं वितार्थं वा तथा ज्ञातं विप्रातं गोर्तमेव वा पुनीह्यस्मांस्ततः स्कन्द यत्किञ्चिन्नृतमूदिं तथागंसं क्षमस्वत्वं स्वकीयाभीष्टलिप्सया सम्प्राप्य तुभ्यं वान्यस्मै यद्वाचानृतमूदिं सौन्दर्यवल्लया सहितम् अम्बया देवसेनया महासेनं भजे देवं सत्येन तपसा सह यो वै पठेद्युहस्यैनं वेदान्तस्तव मादरात् स्कन्दाः कटाक्षास्तस्योच्छैरायुः कीर्तिं प्रजां ददुः स्कन्दस्यैनं वेदपादस्तवं यो भक्त्या नित्यं श्रावयेद्या पठेद्या भूयास्तु ते तस्य मर्त्यस्य शीघ्रं ये कामा दुर्लभा मर्त्यलोके इति स्कन्दवेदपातस्तवः।